ते हन्यमानः पापेन देशात् सम्प्रद्रवन् भयात् शून्येषु तेषु देशेषु विच एतस्मिन्नेव काले तु कश्यपो भगवान् मुनिः तीर्थयात्राप्रसङ्गेन च महीम् वर्षेस्मिन्भारते पुण्ये शुभाशुभफलप्रदे पुष्करं दुष्करगमं ब्रह्मलोकपरदं शिवं प्रयागं यागबहुलं सर्वकिल्बिषनाशनं धर्मक्षेत्रं कुरुक्षेत्रं नैमिषं पापनाशनम् पितृणामालयं पुण्यं हयशीर्षं महात्मनां सर्वपापहरन् दिव्यं तथा चैव चरङ्कटं वाराहपर्वतं पुण्यं पुण्यं पञ्चनदं तथा कालाञ्जनं सगोकर्णं केदारं समहालयं नारायणस्य च स्थानं सपुण्यं पादरिकाश्रमम् सुगन्धां शतकुम्भां च कालिकाश्रममेव च शाकम्भरीं ललितिकां शालिग्रामं पृथोदकम् सुवर्णाख्यं रुद्रकोटिं प्रभासं सागरोदकम् इन्द्रमार्गं मतङ्गस्य वापीं पापप्रसूदिनी अगस्त्यस्याश्रमं पुण्यं तथा तण्डलिकाश्रमम्